ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 16 श्लोका 9। दक्षः तु दक्षस्तु धातुः अतिलालनया धातुरतिलालनया रजः अन्धः रजोन्धः दक्षस्तु धातुरतिलालनया रजोन्धः न अति आदृतः नात्यादृतः त्वयि नात्यादृतस्त्वयि च कष्टं अशान्तिः आसीत् च कष्टमशान्तिरासीत् नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् दक्षस्तु धातुरतिलालनया रजोन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् दक्षस्तु धातुरतिलालनया रजोन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धः स भवत् तनुम् एव शर्वम् येन व्यरुन्धस भवक्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् येन व्यरुन्धस भवक्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् येन व्यरुन्धस भवक्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् दक्षस्तु धातुरतिलालनया रजोन्धः नात्यादृतस्त्वयि च कष्टमशान्तरासीत् येन व्यरुन्धस भवक्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् दक्षस्तु धातुरतिलालनया रजोन्धः नात्यादृतस्त्वयि च कष्टमशान्तरासीत् येन व्यरुन्धस भवक्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् दक्षस्तु धातुरतिलालनया रजोन्धः नात्यादृतस्त्वयि च कष्टमशान्तरासीत् येन व्यरुन्धस भवक्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् दक्षस्तु धातुरतिलालनया रजोन्धः नात्यादृतस्त्वयि च कष्टमशान्तरासीत् येन व्यरुन्धस भवक्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत्